मुञ्चन्तः फलोदकस्नानं या फलेर्या अपलापुष्पायाच पुष्पिनीः बृहत्प्रसूता स्नानो मुञ्चन्तः फलोदकेन स्नापयामि या फलेर्या फलापुष्पायाच पुष्पिनीः बृहत्प्रसूता स्नानो मुञ्चन्तः सर्वभूतानां त्वामिह वक्रये श्रीगन्धां समर्पयामि आयनेते हरायने दूर्वाह्लाश्च पुण्डरीकानि समुद्रस्य गृहायने गन्धद्वारान्दुरादर्शाश्च पुष्पाङ्करीशिनि ईश्वरीगो सर्वभूतानां त्वामिह वक्रये गन्धोदकेन स्नापय गन्धस्नानान्मुग्धस्नानमावष्टां तारभुज्यदातनामहेरणाक्षि यावशतमूर्तः पश्यामि उषितिर्मातरः तस्माक्षान्द आपो जनयधाजनः गन्धोदके स्नापयामि गन्धद्वारान्दुराद नित्यपुष्पाङ्करीष्णीश्वरी सर्वभूता